स्कन्धः अथ चतुश्चत्वारिंशोऽध्यायः 44th chapter श्लोका 26 ततःकूटमनुप्राप्तम् रामप्रहरतां वरः लीलया राजन् सावज्ञं वाममुष्टिना ततःकूटमनुप्राप्तं रामप्रहरतां वरः अवधीर्लीलया राजन् सावज्ञं वाममुष्टिना तदेव हि शलकृष्ण पदापहतशीर्षकः विधा विदीर्णस्तोषलक उभावपि निपेततुः तदेव हि शलकृष्ण पदापहतशीर्षकः विधा विदीर्णस्तोषलकः उभावपि निपेततुः मनोरे मुष्टिके कूटे तोषलके हते तेषा प्रदुद्रुवुर्मल्लाः प्राणपरीप्सवः संसृज्य विजह्रतुः मध्यमानेषु तूर्येषु मृगन्तौ ऋतनूपुरम् प्रजघृषुः सर्वे कर्मणा रामकृष्णयोः कंसं विप्रमुख्याः साधवः साधु साध्विते सर्वे कर्मणा रामकृष्णयोः कृते कंसं विप्रमुख्याः साधवः साधु साध्विते मल्लवर्येषु विद्युतेषु च भोजराट वाक्यं चेदमुवाचः वाक्यं चेदमुवाचः
दुर्वृत्तो निस्सारेतदुर्वृत्तो देवात्मजौ पुरात् देवात्मजो पुरात् वसुदेवात्मजो पुरात् हरत गोपानाम् धनं हरत गोपानां धनं हरत गोपानां नन्दं बद्धीत दुर्मतिम् नन्दं बद्धीत दुर्मतिं नन्दं बद्धीत दुर्मतिं निस्सारेत दुर्वृत्तो वसुदेवात्मजो पुरात् धनं हरत गोपानां नन्दं बद्धीत दुर्मतिम् वसुदेवस्तु दुर्मेधा वसुदेवस्तु दुर्मेधा वसुदेवस्तु दुर्मेधा कामाश्वसत्तमः यदा माश्वसत्तमः अन्यदामाश्वसत्तमः उग्रसेनः पिता चापि उग्रसेनः पिता चापि उग्रसेनः पिता चापि अनुगः परपक्षगः सानुगः परपक्षगः सानुगः परपक्षगः वसुदेवस्तु दुर्मेधा अन्यदामाश्वसत्तमः उग्रसेनः पिता चापि सानुगः परपक्षगः एवं विकथमाने वै एवं विगच्छमाने वै एवं विगच्छमाने वै कंसे प्रकुपितो व्ययः कंसे प्रकुपितो व्ययः कंसे प्रकुपितो व्ययः हिम्नोत्पत्यतरसा लघिम्नोत्पत्यतरसा लघिम्नोत्पत्यतरसा तुङ्गमारुहत् पञ्चमुत्तुङ्गमारुहत पञ्चमुत्तुङ्गमारुहत एवं विगच्छमाने वै कंसे प्रकुपितो व्ययः लघिम्नोत्पत्यतरसा पञ्चमुत्तुङ्गमारुहत मारुषन्तमालोक्य आविशन्तमालोक्य तम् आविशन्तमालोक्य मृत्युमात्मन आसनात् मृत्युमात्मन आसनात् मृत्युमात्मन आसनात् मनस्वी सहसा उत्थाय मनसि सहसा उत्थाय मनसि सहसा उत्थाय गृहेसोऽसि शर्मणि गृहेसोऽसि कर्मणि गृहेसोऽसि कर्मणि तम् आविशन्तमालोक्य मृत्युमात्मन आसनात् मनसि सहसा उत्थाय गृहेसोऽसि कर्मणि कपालिं विचरन्तमाशु तं भगवानं विचरन्तमाशो तं भगवानं विचरन्तमाशो यथा दक्षिणसव्यमम्बरे श्येनं यथा दक्षिणसव्यमम्बरे श्येनं यथा दक्षिणसव्यमम्बरे समग्रही दुर्विशहोग्रतेजा समग्रहे दुर्विशहोग्रतेजा समग्रहे दुर्विशहोग्रतेजा अन्तार्क्ष्यसुतः प्रसह्य चोरगन्धाक्षसुतः प्रसह्य चोरगन्धाक्षसुतः प्रसह्य तं खड्गपाणिं विचरन्तुमाशो श्येनं यथा दक्षिणसव्यमम्बरे समग्रहे दुर्विशहोग्रतेजा चोरगन्धाक्षसुतः प्रसह्य केशेषु चलत्किरीटम् प्रगृह्यकेशेषु चलत्किरीटम् प्रगृह्यकेशेषु चलत्किरीटम् उपात्यरङ्गोपरि तुङ्गमञ्चात् विपाद्यरङ्गोपरि तुङ्गमञ्चात् विपाद्यरङ्गोपरि तुङ्गमञ्चात् मुख्योपरिष्यात् स्वयम् अब्जनाभः तस्योपरिष्टात् स्वयमब्जनाभः तस्योपरिष्टात् स्वयमब्जनाभः विश्वाश्रय आत्मतन्त्रः पादविश्वाश्रय आत्मतन्त्रः पादविश्वाश्रय आत्मतन्त्रः प्रगृह्यकेशेषु चलत्किरीटम् विपाद्यरङ्गोपरि तुङ्गमञ्चात् तस्योपरिष्टात् स्वयमब्जनाभः पादविश्वाश्रय आत्मतन्त्रः
परेतं विचकर्ष भूमौ संपरेकं विचकर्ष भूमौ संपरेकं विचकर्ष भूमौ नैर्यतेभं जगतो विपश्यतः हरिर्यथेभं जगतो विपश्यतः हरिर्यथेभं जगतो विपश्यतः मोह इति शब्दः सुमहान् तथा भूत् आहा इति शब्दः सुमहान् तथा भूत् आहा इति शब्दः सुमहान् तथा भूत् विदितः सर्वजनैर्नरेन्द्र सर्वजनैर्नरेन्द्र उज्ज्वलितैः सर्वजनैर्नरेन्द्र तं संपरेतं विचकर्ष भूमौ हरिर्यथेभं जगतो विपश्यतः आहा इति शब्दः महान् तथा भूत् उदीरितः सर्वजनैर्नरेन्द्र यदोद्विग्नधियातमीश्वरम् सनित्योद्विग्नधियातमीश्वरम् सनित्यदोद्विग्नधियातमीश्वरम् निरन्ददन् वा विचरन् स्वपच्छ्वसन् पिबन्वदन् वा विचरन् स्वपच्छ्वसन् पिबन्वदन् वा विचरन् स्वपच्छ्वसन् चक्रायुधमग्रतो यः तदर्शचक्रायुधमग्रतो यः तदर्शचक्रायुधमग्रतो यः देवरूपं दुरवापमाप तदेवरूपं दुरवापमाप तदेवरूपं दुरवापमाप सनित्यदोद्विग्नधियातमीश्वरम् पिबन्वदन् वा विचरन् स्वपच्छ्वसन् तदर्शचक्रायुधमग्रतो यः तदेव रूपं दुरवापमाप तस्यानुजा भ्रातरोष्टौ तस्यानुजा भ्रातरोष्टौ कन्यग्रोधकादयः कङ्कन्यग्रोधकादयः अभ्यदावन्नभिक्रुद्धा अभ्यधावन्नभिक्रुद्धा निर्वेशकारिणः प्रादुर्निर्वेशकारिणः तस्यानुजा भ्रातरोष्टौ कङ्कन्यग्रोधकादयः अभ्यधावन्नभिक्रुद्धा प्रादुर्निर्वेशकारिणः रभसान्तान्तु तथातिरभसान्तास्तु यत्तान् रोहिणी सुतः यत्तान् लोहिनी सुतः स्त्रय्यत्तान् लोहिनी सुतः अहं परिगमुद्यम्य अहन्तरिकमुद्यम्य ततोऽनिव मृगाधिपः पशूनिव मृगाधिपः तथातिरभसास्तास्तु संयतान् लोहिनी सुतः अहन्तरिकमुद्यम्य पशूनिव मृगाधिपः दुन्दुभयो व्योम्नि निर्दुन्दुभयो व्योम्नि ब्रह्मेशाध्याविभूतयः ब्रह्मेशाद्याविभूतयः किरन्तः तं प्रीताः पुष्पैः किरन्तः तं प्रीताः पुष्पैः किरन्तः तं प्रीताः ऋतुस्त्रियः शंसूर्णऋतुस्त्रियः निर्दुन्दुभयो व्योम्नि ब्रह्मेशाद्याविभूतयः पुष्पैः किरन्तः तं प्रीताः शंसूर्णऋतुस्त्रियः स्त्रियो महाराज तेषां स्त्रियो महाराज तेषां स्त्रियो महाराज वर्णदुःखिताः सुहृन्वर्णदुःखिताः तत्राभियुर्विनिघ्नन्त्यः तत्राभियुर्विनिघ्नन्त्यः साम्यस्सु विलोचनाः
श्रुविलोचनाः शीर्षाग्निश्रुविलोचनाः तेषां स्त्रियो महाराज सुहृन्मरणदुःखिताः तत्राभियुर्विनिघ्नस्यः शीर्षाग्निश्रुविलोचनाः वीरशय्यायाम् वीरशय्यायाम् नालिङ्ग्य शोचतीः सुस्वरं नार्यः विसृजन्त्यो मुहुःशुचः नाथ प्रियधर्मज्ञ नाथ वत्सला हतेन निहता ते सगृहः प्रजाः विरहिता पत्या पुरुषर्षभ शोभते वयमिव नृत्योत्सवमङ्गला नागसां त्वं भूतानां द्रोहमुल्बणम् तेने मां भोदशामीतो दृक्को लभेतशम् सर्वेषामिह भूतानां प्रभवाप्ययः गोप्ता च तदवध्यायी क्वचित् सुखमेधते सर्वेषामिह भूतानां एष हि प्रभवाप्ययः गोप्ता च तदवध्यायी क्वचित् सुखमेधते श्रीशुक उवाच श्रीशुक उवाच राजयोषित आश्वास्य लोकभावनः लौकिकीं संस्थाम् समकारयत्
हतानां समकारयत् श्रीशुक उवाच राजयोजित आश्वास्य भगवान् लोकभावनः यामलौकिकीं संस्थां हतानां समकारयत् मातरं पितरं चैव मातरं पितरं चैव मोचयित्वाथ बन्धनात् रामो ववन्दाते कृष्णरामो ववन्दाते शिरसास्पृश्य पादयोः मातरं पितरं चैव मोचयित्वा च बन्धनात् कृष्णरामो ववन्दाते शिरसा स्पृश्य पादयोः वसुदेवश्च देवदेवसुदेवश्च विज्ञाय जगदीश्वरो विज्ञाय जगदीश्वरो संबन्धनो पुत्रौ संबन्धनो पुत्रौ जातेन शङ्किनौ स्वजातेन शङ्कितो देवकी वसुदेवश्च विज्ञाय जगदीश्वरो कृतसंबन्धनो पुत्रौ स्वजातेन शङ्कितो श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कंसवधो नाम चतुश्चत्वारिंशोऽध्यायः